ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेमदेवहितं यदायुः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात्
सर्वतो मां पाहि पाहि समन्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरं वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अनुस्वारः परतरः अर्धेन्दुलसितम् अर्धेन्दुलसितम् तारेण रुद्धम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् एतत्
स्तवमनुस्वरूपम् गकारः पूर्वरूपम् गकारः पूर्वरूपम् हकारो मध्यमरूपम् हकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् बिन्दुरुत्तररूपम् नादस्सन्धानम् नादस्सन्धानम् सगुंहिता सन्धिः सगुंहिता सन्धिः सैषा गणेशविद्या सैषा गणेशविद्या गणकऋषिः गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता गणपतिर्देवता ॐ गं गणपतये नमः ॐ गं गणपतये नमः एकदन्ताय विद्महे एकदन्ताय विद्महे वक्रतुण्डाय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तम् एकदन्तं चतुर्हस्तम् पाशमङ्कुशधारिणम् पाशमङ्कुशधारिणम् रदं च वरदं हस्तैः रदं च वरदं हस्तैः बिभ्राणं मूषकध्वजम् बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरम् रक्तं लम्बोदरम् शूर्पकर्णकं रक्तवाससम् शूर्पकर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवम् भक्तानुकम्पिनं देवम् जगत्कारणमच्युतम् जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यम् एवं ध्यायति यो नित्यम् स योगी योगिनां वरः स योगी योगिनां वरः नमो व्रातपतये नमो व्रातपतये नमो गणपतये नमो गणपतये नमः प्रमथपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय नमस्ते अस्तु लम्बोदराय एकदन्ताय
विघ्ननाशिने शिवसुताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः वरदमूर्तये नमः एतदधर्वशीर्षं योधीते एतदधर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं सायमधियानो दिवसकृतं पापं नाशयति पापं नाशयति प्रातरधियानो रात्रिकृतं प्रातरधियानो रात्रिकृतं पापं नाशयति पापं नाशयति सायं प्रातः प्रयुज्ञानो सायं प्रातः प्रयुज्ञानो पापो पापो भवति पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति धर्मार्थकाममोक्षं च विन्दति इदमधर्वशीर्षमशिष्याय न तेयम् इदमधर्वशीर्षमशिष्याय न हेयम् यो यदि मोहाद्दास्यति यो यदि मोहाद्दास्यति स पापीयान् भवति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति अनेन गणपतिमभिषिञ्चति सवाग्मी भवति सवाग्मी भवति चतुर्ध्यामनश्नं जपति चतुर्ध्यामनश्नं जपति सविद्यावान् भवति सविद्यावान् भवति इत्यधर्वणवाक्यम् इत्यधर्वणवाक्यम् ब्रह्माध्यावरणं विद्यान् ब्रह्माध्यावरणं विद्यान् न बिभेति कदाचनेति न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति स वै श्रवणोपमो भवति यो लाजैर्यजति यो लाजैर्यजति स यशोवान् भवति स यशोवान् भवति स मेधावान् भवति स
समेधावान् भवति यो मोदकसहस्रेण यजति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति स वाञ्छितफलमवाप्नोति यः साज्यसमिर्भिर्यजति स सर्वं लभते स सर्वं लभते स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् अष्टौ ब्राह्मणान् अष्टौ ब्राह्मणान् अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति स सर्वविद्भवति स सर्वविद्भवति य एवं वेद य एवं वेद इत्युपनिषत् इत्युपनिषत् भद्रं कर्णेभिः शृणुयामदेवाः भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेमदेवहितं यदायुः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।